गत्वा सान्दीपनिमतचतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सकमुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्तं दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यं स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाहाकारुण्येन त्वमपि विवशः प्राणिरोरुद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपि शूनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमयामासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरतं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिधामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नातपायाः आश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितललितं विश्लषत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद् भुवनमदनत्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैराकुला गोपिकास्तास्त्वत्सन्देशैः प्रकृतिमनयत् सोतविज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तद्दद्वार्ता सरसमनयत् कानिचिद्वासरह्नि त्वत्प्रोद्गानैस्सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मितः सैव चोतत्वापलापाः चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयात् उद्धवोऽयं राधायामे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैररमयधयं त्वत्प्रियामुत्पलाक्षीम् ऐष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान्मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगस्तुल्यो वक्ष्यादिति तव गिरा शोकरोन्निर्व्यतास्ताः एवं भक्तिः सकलभुवने
नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलाद् उद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयौगात् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं नारायण अखिलगुरोर्भगवन्नमस्ते।